मम नाम इंद्रायणी. नमो नमः. मम नाम वैद्या मंजुषा पुरंदरे. नमो नमः वैद्य महोदय. इंद्रायणी भगिनी आगच्छतु. किम् अभवत्? कथमस्ति? मम स्वास्थ्यं सम्यक् नास्ति वैद्य महोदय. किम् अभवत् भगिनी? कुत्र वेदना अस्ति वा? संपूर्ण शरीरे वेदना अस्ति. ज्वरः अपि अस्ति. रात्रि समये कासः अपि अस्ति. कदा आरभ्य समस्या अस्ति? चतुर्दिवसेभ्यः पूर्वतः. भगिनी चिकित्साया कृते अद्य आगच्छति तर्हि? अहम् आपणात् औषधिं स्वीकृतवती, किन्तु वेदनायां कोऽपि अन्तर् नास्ति. स्वयमेव औषधिं स्वीकरोतु भगिनी. एषः सम्यक् नास्ति. आं महोदय. अत्र उपविशतु भगिनी. अहम् अन्वेषणं करोमि. नासिकाभ्यां दीर्घं श्वासं गृह्णातु. दीर्घं श्वासं निक्षिपयतु. पुनः एकदा दीर्घं श्वासं गृह्णातु. दीर्घं श्वासं निक्षिपयतु. इंद्रायणी भगिनी मुखम् उद्घाटयतु. मुखम् उद्घाटयतु. कंठः सम्यक् नास्ति भगिनी. इदानीं शृणोतु भगिनी. अहं भवत्याः कृते औषधिं ददामि. एतां वटिकां दिने 3 वारं जलेन सह स्वीकरोतु. क्वाथम् अपि पिबतु 2 वारं. वारं वारम् उष्णं जलं पिबतु. उष्णेन जलेन सह गण्डूषं करोतु. विश्रामं करोतु. इदानीं ग्रीष्म ऋतोः वर्षा ऋतोः सन्धिकाल भवति. विषाणु संसर्गः सत्वरं भवति. शीतम् आम्लम् अन्नं न खादतु. दिनत्रयानन्तरं पुनः आगच्छतु. अहं भवत्याः अन्वेषणं करिष्यामि. अहं कदा स्वस्थं भविष्यामि महोदय? औषधिं स्वीकरोतु सम्यक्तया. शीघ्रं स्वस्था भविष्यति महोदय. भगिनी चिन्ता मास्तु. धन्यवाद महोदय. अहं दिनत्रयानन्तरम् आगमिष्यामि. धन्यवादः. आं भगिनी आगच्छतु. नमो नमः. नमो नमः. साधु.